मन्त्रवादिन्याः पेटिका। मौक्तिकवणिजः मुरहरस्य चत्वारः पुत्राः। ज्येष्ठाः त्रयः अपि बुद्धिमन्तः आसन्। ते पितुः वाणिज्ये साहाय्यं कुर्वन्ति स्म। अन्तिमः पुत्रः वेङ्कटेशः मन्दबुद्धिः आसीत्। सर्वे तं मन्दमतिः इति उपहसन्ति स्म। अतः गच्छता कालेन वेङ्कटेशः मन्दमतिः वेङ्कटेशः इत्येव परिचितः जातः। बाल्ये एव वेङ्कटेशस्य माता मृता आसीत्। मुरहरः पुत्रं वेङ्कटेशं बहु इच्छति स्म। ज्येष्ठपुत्रत्रयस्य अपि विवाहः सम्पन्नः। स्नुषाः एव कुटुम्बस्य कार्यभारस्य निर्वहणम् आरब्धवत्यः। श्वशुरः वेङ्कटेशम् अधिकम् इच्छति स्म, यत् सः विषयः स्नुषाणां कोपाय भवति स्म। यदि वेङ्कटेशस्य विवाहः भविष्यति तर्हि तस्मिन् परिवर्तनं भवेत् इति मुरहरस्य चिन्तनम् अपेक्षा च। परन्तु वेङ्कटेशस्य विषयं ज्ञातवत्सु ग्रामजनेषु कोऽपि स्वपुत्रीं तस्मै दातुं सिद्धः न आसीत्। वेङ्कटेशस्य विवाहचिन्तया एव मुरहरः दिवङ्गतः। तदनन्तरं वेङ्कटेशस्य कष्टकालः आरब्धः। तस्य भ्रातृजायाः तेन सर्वाणि कार्याणि कारयन्ति स्म। एकदा पतीनाम् अनुपस्थितौ वेङ्कटेशस्य भ्रातृजायाः तिस्रः अपि भोजनशालायाम् उपविष्टवत्यः। सर्वथा अनुपयोगी एषः वेङ्कटेशः मूषकः इव गृहे जीवन् अस्ति। आजीवनम् एतस्य पालनं महते क्लेशाय एव इति उक्तवती ज्येष्ठा भ्रातृजाया। एतस्मै परममूर्खाय कोऽपि पुत्रीं न ददाति। यदि कोऽपि दद्यात् तर्हि अपि पत्नीसहितः एषः अस्माभिः एव पोषणीयः स्यात् इति उक्तवती द्वितीया भ्रातृजाया। सः वृद्धः वराकस्य एतस्य पालनदायित्वम् अस्मासु आरोप्य अस्मान् कष्टसागरे पातितवान् इति उक्तवती तृतीया भ्रातृजाया। कथञ्चित् वेङ्कटेशस्य पीडातः मुक्ताः भवेम इति परस्परं वार्तालापं कृतवत्यः ताः यातरः। तावता कार्यं कृत्वा श्रान्तः वेङ्कटेशः एतासां समीपम् आगत्य महती बुभुक्षा, खादितुं यत्किमपि दीयताम् इति उक्तवान्। अनुक्षणं तिस्रः अपि भ्रातृजायाः वेदनाम् अभिनयन्त्यः प्रकोष्ठे कटं प्रसार्य शयितवत्यः। ताः दृष्ट्वा उद्विग्नः वेङ्कटेशः, भवतीनां किम् अभवत्? अनारोग्यं वा? पिता इव भवत्यः अपि किं मृताः भवन्ति? इति पृष्टवान्। मम शिरसि कोऽपि मुद्गरेण ताडयति इव महती पीडा मम। एतदर्थं श्यामवर्णस्य सर्पस्य दंष्ट्रां दग्ध्वा तस्य धूमः स्वीकरणीयः, अन्यथा एषा पीडा न निर्गच्छति इति उक्तवती ज्येष्ठा भ्रातृजाया। महतः शिलाखण्डस्य अधः अस्मि इव अनुभवं प्राप्नोमि अहम्। उदरे महती वेदना भवन्ती अस्ति। एतदर्थं व्याघ्रस्य क्षीरेण जीरकं मिश्रीकृत्य तत् पातव्यम्, तदा एव वेदना निर्गच्छति इति उक्तवती द्वितीया भ्रातृजाया। सिकताभिः पूरिते इव नेत्रे ज्वलतः। एतदर्थं ब्रह्मराक्षस्याः शृङ्गस्य पिष्टेन शरीरं लेपनीयम्, तदा एव एषः पीडा शान्ता भवेत् इति उक्तवती तृतीया भ्रातृजाया। एताभिः पीडाभिः स्वयं पीडितः इव दुःखम् अनुभवन् वेङ्कटेशः ताः उद्दिश्य, भ्रातृजायाः, धनं ददातु, आपणं गत्वा आवश्यकानि सर्वाणि वस्तूनि आनेष्यामि इति उक्तवान्। एतानि आपणे न लभ्यन्ते,
अरण्ये भवन्ति एतानि। भवतः अग्रजानां तु किञ्चित् अपि समयः नास्ति। तत्कारणतः ते अरण्यं गत्वा एतानि आनेतुं न शक्नुवन्ति। अतः एतया पीडया अस्माभिः मरणम् एव प्राप्तव्यम् इति उक्त्वा उच्चैः रोदनम् आरब्धवत्यः ताः भ्रातृजायाः। तासां पीडां द्रष्टुम् अशक्तः मृदुहृदयः वेङ्कटेशः अहम् इदानीम् एव अरण्यं गत्वा सर्वाणि वस्तूनि आनेष्यामि इति वदन् ततः प्रस्थितवान् एव। तस्य गमनसमनन्तरम् एव उत्थाय अद्य वेङ्कटेशः निश्चयेन सर्पेण दष्टः भविष्यति इति सन्तोषेण उक्तवती ज्येष्ठा भ्रातृजाया। यदि सः दर्पेण दष्टः न भविष्यति तर्हि निश्चयेन व्याघ्रेण मारितः भविष्यति इति आनन्देन उक्तवती द्वितीया भ्रातृजाया। यदि उभयथापि न भविष्यति तर्हि निश्चयेन ब्रह्मराक्षसी तं खादिष्यति एव इति सोत्साहम् उक्तवती तृतीया भ्रातृजाया। वेङ्कटेशः सर्पव्याघ्र ब्रह्मराक्षसीनाम् अन्वेषणं कुर्वन् अरण्ये किञ्चित् दूरं यावत् गतवान्। तदा एव सर्वत्र अन्धकारः प्रसृतः। सः कांश्चन सर्पान् ग्रहीतुं प्रयत्नं कृतवान्, परन्तु ते श्यामवर्णीयाः न आसन् इति कारणतः तान् न गृहीतवान् सः। ततः सः अरण्ये बहुदूरं यावत् गतवान्, तथापि सर्वत्र शशशृगालादयः एव तेन दृष्टाः, न तु व्याघ्रादयः। सः महत्या बुभुक्षया पीडितः सन् अये ब्रह्मराक्षसी, कुत्र अस्ति भवती? मम पुरतः आगच्छतु तावत् इति उच्चैः उक्तवान्। तस्मिन् एव प्रदेशे गिरेः उपरि कुटीरं निर्मीय स्वपुत्र्या सह निवसति स्म मन्त्रवादिनी महादेवी। सा एतं शब्दं श्रुतवती। महादेवी दीपं गृहीत्वा बहिः आगत्य, कः भवान्? अर्धरात्रे महादेव्याः मम गृहस्य समीपम् आगतस्य उच्चैः कोलाहलं कुर्वन् अस्ति खलु? कियद्धार्ष्ट्र्यं भवतः इति उक्तवती। वेङ्कटेशः महादेवीम् आश्चर्येण पश्यन्, एतं प्रदेशं परितः श्यामवर्णस्य सर्पाः, महाव्याघ्राः, राक्षसाः वा न निवसन्ति किम् इति पृष्टवान्। तेषां सर्वेषामपेक्षया श्रेष्ठा घोरा मन्त्रवादिनी महादेवी अहम् एव अस्मि खलु? भवतु, एतस्मिन् काले एतानि किमर्थम् आवश्यकानि भवते इति आश्चर्येण पृष्टवती महादेवी। वेङ्कटेशः स्वस्य भ्रातृजायानां पीडाः, तासां परिहारोपायान् च उक्त्वा तत्सर्वं स्वीकृत्य मया इदानीम् एव गन्तव्यम्। ताः बहुसमयं यावत् पीडाम् अनुभोक्तुं न शक्नुवन्ति इति उक्तवान्। एषः अत्यन्तं मुग्धः अस्ति। एतस्य मारणार्थं दुष्टाभिः भ्रातृजायाभिः कृताः उपायाः एते इति ज्ञातवती महादेवी। भवान् जन्मतः साहसी इति मन्ये। इदानीं भवान् बुभुक्षितः अस्ति खलु? बुभुक्षानिवारणम् आदौ करणीयम्। आगच्छतु, एताः रोटिकाः प्रथमं खादतु इति वदन्ती तं मञ्चे उपवेशितवती। अनन्तरं महादेवी एकस्यां कांस्यस्थालिकायां चतस्रः रोटिकाः, किञ्चित् शिलीन्ध्रस्य व्यञ्जनं च स्थापयित्वा आनीय वेङ्कटेशाय दत्तवती। सः शीघ्रं तत्सर्वं समाप्य मधुरजलं पीत्वा अम्ब अरण्यकुक्कुटस्य मांसस्य खादनस्य अनन्तरं ग्रामकुक्कुटस्य मांसं रसहीनम् एव भासते इति सन्तोषेण उक्तवान्। तच्छ्रुत्वा उच्चैः हसन्ती महादेवी, वत्स, तत् कुक्कुटस्य मांसं न, अपि तु शिलीन्ध्रस्य व्यञ्जनम्।
अत्यन्तं रूपवती मम पुत्री स्वर्णमञ्जरी एव तत् व्यञ्जनं सज्जीकृतवती इति उक्तवती। कुटीरात् बहिः श्रुतेन सम्भाषणेन स्वर्णमञ्जर्याः निद्राभङ्गः तावता जातः। सा शयाना एव अम्ब, नेपालतः भवतः गुरुः आगतः किम्? इदानीं विद्यमानं मन्त्रज्ञानम् अपर्याप्तं किम्? इदानीम् एव मन्त्रवादिन्याः पुत्री इति कारणतः मां परिणेतुं कोऽपि अग्रे न आगच्छति। भवत्याः पुत्री अभवम् इति कारणतः वनवासिनी इव आजीवनम् एतस्मिन् कुटीरे एव मया जीवनं यापनीयम् आपतितम् इति उक्तवती कोपेन। महादेवी किमपि उत्तरं न दत्तवती। सा वेङ्कटेशम् उद्दिश्य, वत्स, प्रातः पर्यन्तं भवान् एतस्य मञ्चस्य उपरि एव निद्रां करोतु। प्रातः भवता अपेक्षितानि वस्तूनि अहम् आनीय दास्यामि इति उक्त्वा मन्त्रदण्डेन कुटीरं परितः एकां रेखां लिखितवती। अनुक्षणं तत्र अग्निः उत्पन्नः। भयं मास्तु, अग्निः अस्ति चेत् कोऽपि प्राणी अत्र न आगमिष्यति इति उक्त्वा महादेवी कुटीरस्य अन्तः गतवती। अनुक्षणं वेङ्कटेशः निद्रितः जातः। निद्रां कर्तुं प्रयतमानां स्वर्णमञ्जरीम् उद्दिश्य महादेवी उक्तवती, अनन्तरं निद्रां करोतु। प्रथमं बहिः शयानं युवकं दृष्ट्वा तस्य परिणयार्थं भवत्याः अङ्गीकारः अस्ति वा न वा इति वदतु इति। स्वर्णमञ्जरी कुटीरस्य द्वारम् उद्घाट्य दृष्टवती। मन्दप्रकाशे शयानः सुदृढः वेङ्कटेशः मन्मथः इव सुन्दरः दृष्टः तया। लज्जया द्वारं पिधाय अन्तः आगतवतीं पुत्रीं दृष्ट्वा महादेवी, प्रातः तेन युवकेन सह भवत्याः विवाहः भविष्यति। सः यद्यपि मुग्धः तथापि बहु उत्तमः अस्ति। अपि च अत्यन्तं बुद्धिमत्याः भवत्याः विवाहः पूर्वजन्मनः पुण्यविशेषस्य कारणतः केनचित् मुग्धेन सह भविष्यति इति उक्तवन्तः सन्ति मम गुरवः नेपालभट्टाः इति उच्चैः हसन्ती उक्तवती। अनन्तरम् अरुणोदयकाले यदा कुक्कुटाः शब्दं कृतवन्तः तदा सा वेङ्कटेशम् उत्थाप्य, वत्स, भवान् मम पुत्रीं स्वर्णमञ्जरीं वृणोति चेत् भवता अपेक्षितं सर्वम् अपि वरदक्षिणारूपेण दास्यामि इति उक्तवती। भ्रातृजायाः पीडामुक्ताः भवन्ति चेत् पर्याप्तम् इति चिन्तितवान् वेङ्कटेशः। अस्तु, निश्चयेन तां वृणोमि इति उक्तवान्। महादेवी अनुक्षणं गिरेः उपरि स्थिते देवालये पुष्पहारविनिमयद्वारा तयोः विवाहं कृतवती। अनन्तरं ग्रामात् एकं शतकम् आनीय वेङ्कटेशं पुत्रीं च उपवेश्य एकां पेटिकां शकटेन स्थापयित्वा वेङ्कटेशम् उद्दिश्य, वत्स, भवतः भ्रातृजायानां निमित्तम् उपायनानि, ताभिः अपेक्षितानि वस्तूनि चापि एतस्यां सन्ति इति उक्त्वा तौ प्रेषितवती। तस्मिन् दिने सायङ्काले पत्न्या सह आगत्य गृहस्य पुरतः अवतीर्णवान् वेङ्कटेशः। एतावती काले वेङ्कटेशः मरणं प्राप्य परलोकं गतः स्यात् इति चिन्तितवत्यः आसन् तस्य भ्रातृजायाः। परन्तु इदानीम् अत्यन्तं सुन्दर्या वध्वा सह आगतवन्तं तं दृष्ट्वा ताः निरताम् आश्चर्यचकिताः जाताः। शकटचालकः पेटिकाम् आनीय गृहस्य अन्तः स्थापयित्वा गतवान्। वेङ्कटेशेन सह अन्तः प्रवेष्टुम् उद्युक्तां सुवर्णमञ्जरीं द्वारे एव स्थगयित्वा, भवती अन्तः प्रविशति चेत् भवत्याः पादौ भग्नौ करिष्यामि। वराकी भवती हावभावादिभिः वशीकृत्य वरदक्षिणया विना एव अस्माकं देवरं वृतवती किम् इति पृष्टवत्यः।
भवतीभिः अपेक्षितं सर्वम् अपि पेटिकायाम् अस्ति इति वदतु इति उक्तवती अस्ति मम श्वश्रूः इति वदन् पेटिकां प्रकोष्ठे स्थापितवान् वेङ्कटेशः। तस्य वचनं श्रुत्वा ताः भ्रातृजायाः एषः कथं मरणात् मुक्तः जातः, कथं वा प्राप्तुम् अशक्यानि अपि वस्तूनि प्राप्तवान् इति चिन्तवत्यः आश्चर्येण मूकाः जाताः। कुतूहलं निरोद्धुम् अशक्ता ज्येष्ठा भ्रातृजाया झटिति प्रकोष्ठं प्रविश्य पेटिकाम् उद्घाटितवती। तावता अन्ततः श्यामवर्णीयः महान् सर्पः फणाः प्रसार्य उत्थितवान्। भीता सा अनुक्षणं पेटिकां पिधाय प्रकोष्ठात् बहिः आगत्य किमर्थं द्वारे स्थितवन्तौ भवन्तौ, अन्तः आगच्छताम् इति वदन्ती वेङ्कटेशं स्वर्णमञ्जरीं च स्वागतीकृतवती। अनन्तरं द्वितीया भ्रातृजाया शीघ्रातिशीघ्रं प्रकोष्ठं प्रविश्य पेटिकाम् उद्घाट्य दृष्टवती। पेटिकायाः अन्तः तया भयङ्करः व्याघ्रः दृष्टः। भयेन विसञ्ज्ञातां गतवती इव सा क्षणाभ्यन्तरे कष्टेन कथञ्चित् प्रकोष्ठात् बहिः आगत्य सा किमर्थं भवन्तौ तथा स्थितवन्तौ उपविश्यताम् इति उक्त्वा मञ्चं दर्शितवती। तावता तृतीया भ्रातृजाया अपि प्रकोष्ठं गत्वा पेटिकायाः अन्तः दृष्टवती। तस्याः शृङ्गयुक्ता दीर्घरोमयुक्ता ब्रह्मराक्षसी रक्तनेत्रेण पश्यन्ती जृम्भणं कृतवती उपविष्टा तया दृष्टा। तां दृष्टवत्याः तृतीयभ्रातृजायायाः हृदयं क्षणं यावत् स्तब्धम्। कम्पमाना सा धावन्ती बहिः आगत्य वेङ्कटेशं तस्य पत्नीं च उद्दिश्य महती बुभुक्षा स्यात् खलु भवतोः, पादं प्रक्षाल्य आगच्छताम्, भोजनं परिवेशयामि इति उक्तवती। तिस्रः भ्रातृजायाः अपि स्वस्थाः जाताः इति भावयन् वेङ्कटेशः भवतीनां वेदना न्यूना जाता इति भासते। एषा पेटिका अस्माकं प्रकोष्ठे एव भवतु। भवतीनाम् आवश्यकता यदा भवति तदा अपेक्षितं वस्तु स्वीकुर्वन्तु इति उक्तवान्। भवन्तौ बालौ, भवद्भ्यां किं दातव्यं भवेत्? वस्तुतः तु भवतोः योगक्षेमम् अस्माभिः द्रष्टव्यम् इति उक्तवत्यः भ्रातृजायाः। महादेवी जानाति स्म यत् यावत् पेटिका एतयोः प्रकोष्ठे भविष्यति तावत् पुत्री जामात्रोः किमपि कष्टं न भविष्यति। तौ यथा इच्छतः तथैव सर्वं प्रचलिष्यति इति वस्तुतः तया यथा चिन्तितं तथैव प्रवृत्तम् अपि।